सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कुण्डलः कश्चन सदाचारी वृद्धः ब्राह्मणः। सः वेदशास्त्रज्ञः आसीत्। कुण्डलस्य पुत्रः सुकर्मा महान् पितृभक्तः। सः पितुः सकाशादेव वेदशास्त्रयोः अध्ययनं करोति स्म। श्रद्धया मातुः पितुश्च सेवां करोति स्म। सुकर्मा मातृदेवो भव पितृदेवो भव इति वचनं विनालोपं पालयति स्म। प्रतिदिनं नदीतः जलम् आनीय माता पित्रोः स्नानं कारयति। समये रुचिकरं पाकं कृत्वा परिवेशयति। ग्रीष्मकाले तौ व्यजनेन वीजयति। शीतकाले काष्ठैः अग्निं प्रज्वाल्य शैत्यं निवारयति। रात्रौ जागरितः सन् एव तयोः सेवां करोति। एवं च मातापित्रोः सेवायामेव तस्य सर्वः अपि समयः व्ययितः भवति। तस्मिन् काले एव पिप्पलः नाम कश्चन तपस्वी निवसति स्म। सः आश्रमे तिष्ठन् घोरं तपः आचरति। तस्य तपः प्रभावेण प्राणिनः अपि जातिवैरं परित्यज्य सहैवम् आनन्देन निवसन्ति स्म। पिप्पलः वर्षं यावत् जलम् अन्नं च अस्वीकृत्य वायुमात्रं सेवमानः तपः आचरितवान्। तपसः प्रभावेण तस्य शरीरे अपूर्वं तेजः प्राकाशत। सन्तुष्टाः देवाः तस्य उपरि पुष्पवृष्टिं कृतवन्तः। इन्द्रः प्रत्यक्षः भूत्वा वरं याचतु इति उक्तवान्। पिप्पलः अशेषं विश्वं मम अधीनं भवतु इति वरं याचितवान्। इन्द्रः तथास्तु इति उक्तवान्। परन्तु वरप्राप्त्या पिप्पलः अहङ्कारी जातः। प्रपञ्चे मत्सदृशः तपस्वी अन्यः कोऽपि नास्ति, अहमेव सर्वश्रेष्ठः इति सः चिन्तितवान्। पितामहः ब्रह्मा पिप्पलस्य गर्वः निवारणीयः इति निश्चितवान्। अतः सः सारसरूपं धृत्वा पिप्पलस्य समीपं गतवान्। उक्तवान् च, भवान् किमर्थम् आत्मानं श्रेष्ठं मन्यते? एषः भवतः अहङ्कारः। महत्तपः कृत्वा अपि भवान् ज्ञानं न प्राप्तवान्। कुण्डलस्य पुत्रः सकर्मा भवदपेक्षया ज्ञानी अस्ति। यद्यपि सः यज्ञयागादिकं न कृतवान्, भवान् इव कठोरं तपः अपि न आचरितवान्, तथापि सः बालकः मातापित्रोः सेवया एव तादृशं ज्ञानं प्राप्तवान् इति। एतेन आश्चर्यचकितः पिप्पलः तदा एव सुकर्मणः समीपं गतवान्। तं पृष्टवान् च, भवान् कथम् एतादृशं ज्ञानं सम्पादितवान् इति। सुकर्मा विनयेन पिप्पलं नमस्कृत्य उक्तवान्, ब्रह्मन्, अहं किमपि न जानामि। न मया यज्ञः कृतः, न वा तीर्थाटनं कृतं, तपः अपि न आचरितम्। अहं तु मातापित्रोः सेवामेव कृतवान्। अहं चिन्तयामि यत् मातापित्रोः सेवायाः श्रेष्ठतमम् अन्यत् कार्यं नास्ति। तयोः सेवायाः परिणामतः एव अहं कामपि सिद्धिं प्राप्तवान् स्याम् इति। सुकर्मणः वचनं श्रुतवतः पिप्पलस्य ज्ञाननेत्रे उद्घाटिते। तस्य गर्वः अपि अपगतः। सः विनयशीलः सञ्जातः।